ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् 39तमं दशकम्। योगमाया नयनादिवर्णनम्। भवन्तमयमुद्वहन् यदुकुलोद्वहो निस्सरन् ददर्श गगनोच्चल जलपरां कलिन्दात्मजाम्। अहो सलिलसञ्चय स पुनरैन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपतमेयतामाययौ। प्रसुप्तपशुपालिकान् विभृतमारुदद्बालिकाम् अपावृतकवाटिकां पशुपवाटिका माविशन्। भवन्तमयमर्पयन् प्रसवतल्पके तत्पदात् वहन् कपटकन्यकां स्वपुरमागतो वेगतः। ततस्त्वदनुजारवक्षपितनिद्रवेगद्रवत् फटोत्करनिवेदितप्रसववार्तयै वार्तिमान्। विमुक्तचिकुरोत्करस्त्वरितमापतन् भोजराट् अतुष्ट इव दृष्टवान् भगिनिका करे कन्यकाम्। ध्रुवं कपटशालिनो मधुहरस्य माया भवेत्। असाविति किशोरिकां भगिनिका करालिङ्गिताम्। विपो नलिनीकान्तरादिव मृणालिकामाक्षिपन् नयं त्वदनुजामजामुपलपट्टके पिष्टवान्। ततो भवतुपासको झटिति मृत्युपाशादिव प्रमुच्य तरसैव सा समधिरूढ रूपान्तरा। अधस्थलमजग्मुषी विकसदष्टबाहुस्फुरन् महायुधमहो गता किल विहाय सा दिद्युते। नृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्त्यतां ते हितम्। इति त्वदनुजा विभो खलमुदीर्य तं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिरान्येयुषी। प्रगे पुनरगात्मजा वचनमीरिता भूभुजा प्रलम्बबकपूतना प्रमुखदानवा मानिनः। भवन्निधनकाम्यया जगति बभ्रमुर्निर्भयाः कुमारकविमारकाः किमिव दुष्करं निष्कृपैः। ततः पशुपमन्दिरे त्वयि मुकुन्दनन्दप्रिया प्रसूतिशयने शये रुदति किञ्चिदञ्चत्पदे। विबुध्य वनिता जनैस्तनयसम्भवे घोषिते मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम्। अहो खलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्तिके प्रथममापि बन्त्यादृशा। पुनस्तनभरन्निजं सपदि पाययन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तो जिताः। भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो विजकुलाय किन्नाददात्। तथैव पशुपालकाः किमु न मङ्गलन्ते निरे जगत्त्रितयमङ्गल त्वमिह पाहि मामामयात्। इति श्रीमन्नारायणीये योगमाया नयनादिवर्णनन्नाम 49तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।